श्री गोपालविंशतिः स्वामी वेदान्तदेशिक श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वन्दे बृन्दावनचरं वल्लवी जनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम् वन्दे बृन्दावनचरं वल्लवी जनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम् वाचं निजाङ्गरसिकां प्रसवीक्षमाणो वक्त्रारविन्दविनिवेशित पाञ्चजन्यः वर्णत्रिकोणरुचिरेवर पुण्डरीके बद्धासनो जयति वल्लभ चक्रवर्ती आम्नाय गन्धिरुतितस्फुरितातरोष्टम् आस्राविलेक्षणम् अनुक्षणमन्दहासम् गोपालडिम्बवपुषम् कुहना जनन्याः प्राणस्तनन्दयमवैमि परं पुमांसम् आविर्भवत्वनिभृतावरणं पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादम् दध्नानि मन्दमुकरेण निबद्धताळम् नाथस्य नन्दभवने नवनीतनाट्यम् हर्तुं कुम्भे विनिहितकर स्वादुहय्यङ्गवीनम् दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषाम् पायादीशत् प्रचलितपदो नापगच्छन्न तिष्ठन् मिथ्या गोपा सपति नयने मेलयन् विश्वगोप्ता व्रजयोषितपाङ्गवेदनीयम् मधुराभाग्यमनन्य भोग्यमीडे वसुदेव वसुस्तनन्दयम् तत् किमपि ब्रह्म किशोरभावदृश्यम् परिवर्तितकन्दरम् भयेन स्मितपुल्लादरपल्लवम् स्मरामि विटपित्वनिरासकम् कयोश्चित् विपुलोलूकलकर्षकम् कुमारम् निकटेषु निशामयामि नित्यम् निगमान्तैरधुनाभिमृग्यमाणम् यमलार्जुनदिष्टबालकेलिम् यमुना साक्षिकयौवनम् युवानम् पदवीमदवीयसीम् विमुक्तेः अटवी सम्बदमम्बुवाहयन्तीम् अरुणादरसाविलाक्षवंसाम् करुणाम् कारण मानुषीम् भजामि अनिमेष निषेवनीयमक्ष्णोः अजहत्यौवनम् आविरस्तु चित्ते कलहायितकुन्तलम् कलापैः करुणोन्मादकविप्रमम् महो मे अनुयायि मनोज्ञवंसनालैः अवतु स्पर्शितवल्लवी विमोहैः अनकस्मितशीतलैरसौ माम् अनुकम्पासरितम्बुजैरपाङ्गैः अदराहितचारुवंशनाळाः मकुटालम्पि मयूर पिञ्चमालाः हरिनीलचिलाविभङ्गलीला प्रतिभासन्तु ममान्तिमप्रयाणे अखिलानवलोकयामि कालान् महिलादीनभुजान्तरस्य यूनः अभिलाषपदम् प्रजाङ्गनानाम् अभिलाभक्रमदूरमाभिरूप्यम् हृदिमुक्तशिखण्डमण्डन लिखितकेन ममैष शिल्पिना मदनादुरवल्लवाङ्गना वदनाम्भोज
दिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनद्विषे कलयामि विमुक्तवल्लवी वलयाभाषितमञ्जुवेणवे जयति ललितवृत्तिं शिक्षितो वल्लवीनां शीतलवलयसिञ्चाशीतलैर्हस्ततालैः अखिलभुवनरक्षा गोपवेशस्य विष्णोः अधरमणिसुधायामंसवान् वंसनाळः चित्राकल्पः सवसि कलयन् लाङ्गलीकर्णपूरम् बर्होत्तं स्फुरितचिकुरो बन्धुजीवं ददानः गुञ्जाबद्धा मुरसि ललितां धारयन् हारयष्टिम् गोपस्त्रीणां जयति कितवः गोपिकौमारहारी लीलायष्टिं करकिसलये दक्षिणे न्यस्यदन्याम् अंसे देव्याः पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखला दत्तवेणुः गुञ्जापीतस्फुरितचिकुरो गोपकन्या भुजङ्गः प्रत्यालीढस्थितमधिगतां प्राप्तगादाङ्गपालीं पश्चादिच्छन्मिलितनयनां प्रेयसीं प्रेक्षमाणः वस्त्रायन्द्रप्रणितकरो भक्तजीवातुरव्यात् वारिक्रीडा निबिडवसनो वल्लवी वल्लवो नः वासो हृत्वा दिनकरसुधा सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखाम् सव्रीडापि तदनुवसने तापिरप्यत्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः वासो हृत्वा दिनकरसुधा सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखाम् सव्रीडाभित्तदनुवसने तापिरप्यत्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमतियौवतः प्रियम् इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतः प्रियम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।